శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః శృణ్వన్నోతిభిశ్చేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి. త్వమేవ కేవలం కర్తాసి. త్వమేవ కేవలం ధర్తాసి. త్వమేవ కేవలం హర్తాసి. త్వమేవ సర్వం కల్విదం బ్రహ్మాసి. త్వం సాక్షాదాత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాంగ్మయస్త్వం చిన్మయః త్వమానందమయస్త్వం బ్రహ్మమయః. త్వం సచ్చిదానందాద్వితీయోసి. త్వం ప్రత్యక్షం బ్రహ్మాసి. త్వం జ్ఞానమయోऽభిజ్ఞానమయోసి. సర్వం జగదిదం త్వత్తో జాయతే. సర్వం జగదిదం త్వత్తస్థిష్టతి. సర్వం జగదిదం త్వయి లయమేష్యతి. సర్వం జగదిదం త్వయి ప్రతీతి. త్వం భూమిరాపో నలో నిలో నభః. త్వం చత్వారి వా ఆత్పదాని. త్వం గుణత్రయాతీతః. త్వం అవస్థాత్రయాతీతః. త్వం దేహత్రయాతీతః. త్వం కాలత్రయాతీతః. త్వం మూలాధారస్థితోऽసి నిత్యం. త్వం శక్తిత్రయాత్మకః. త్వాం యోగినో ధ్యాయంతి నిత్యం. త్వం బ్రహ్మాస్త్వం విష్ణుస్త్వం రుద్రస్త్వం ఇంద్రస్త్వం అగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ భూర్భువస్సు భరోం. గణాదీం పూర్వముచ్చార్య వర్ణాదీం తదనంతరం అనుస్వారః పరధరః అర్ధేందులసితం తారేణ రుద్ధం. ఏతత్తవమనుస్వరూపం గకారః పూర్వరూపం అకారో మధ్యమరూపం అనుస్వారశ్చాహాంత్యరూపం బిందురుత్తరరూపం నాథः సంధానం సగంహితా సంధిః. సైషా గణేశ విద్యా గణకరిషిః నిశ్రుద్గాయత్రీ ఛందః గణపతిర్దేవతా. ఓం గం గణపతయే నమః. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఏకదంతం చతుర్హస్తం పాశమన్కుశధారిణం రథం శబరదం హస్తైర్బిభ్రాణం మూషకధ్వజం రక్తం లంబోదరం శూర్పకర్ణకం రక్తవాసుతం రక్తగంధానులిప్తాంగం రక్తపుష్పైసుపూజితం భక్తానుకంపినం దేవం జగత్కారణమచ్యుతం. ఆవిర్భూతం సృష్ట్యాదో ప్రకృతే పురుషాత్మనం ఏవం ధ్యాయతి నిత్యం సయోగి యోగినాం వరః. నమో వ్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్తు లంబోదర ఏకదంతాయ విఘ్ననాశినే శివసుతాయ వరదమూర్తయే నమః. ఓం నిధనపతయే నమః. నిధనపదాంతికాయ నమః. ఊర్ధ్వాయ నమః. ఊర్ధ్వలింగాయ నమః. హిరణ్యాయ నమః. హిరణ్యలింగాయ నమః. స్వర్ణాయ నమః. స్వర్ణలింగాయ నమః. లింగాయ నమః. లింగలింగాయ నమః. భవాయ నమః. భవలింగాయ నమః. సర్వాయ నమః. సర్వలింగాయ నమః. శివాయ నమః. శివలింగాయ నమః. జలాయ నమః. జలలింగాయ నమః. ఆత్మాయ నమః. ఆత్మలింగాయ నమః. కర్మాయ నమః. కర్మలింగాయ నమః. ఏతత్తోమస్య సూర్యస్య సర్వలింగస్థాపయతి పాణిమంత్రం పవిత్రం తద్యోజాతం ప్రపద్యామి తద్యోజాతాయ వై నమో నమః. భవే భవేనాతి భవే భవస్వమాం భవోద్భవాయ నమః.
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राज्यस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे स्वर्णवक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् महादेवे च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् महावीराय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् हरिः ओम् सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यम् उदामृतध्वस्येषानः यदन्येनाधिरोहति एतावानस्य महिमा अथाध्यायागश्च पौरुषः आदोहोऽस्य विश्वाभूतानि विमानस्यामृतन्ते यथादोर्भवदहेत् पुरुषः आदोऽस्य हेहाद्भवात् पुनः ततो विश्वं विक्रामत् आशनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः तजातो अत्यरिष्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्भतः वसन्तो अस्यासीधाज्यम् ग्रीष्मयुग्मः शरद्भवे सप्तास्यासन् परितयः त्रिसप्तः समितः कृताः देवायत्यज्ञम् तन्वानाः अपद्मन् पुरुषं पशुम् तं यज्ञं वरेलिप्राक्षन् पुरुषं जातवः कृतः तेन देवायजन्ता आध्यार्षयश्च ये तस्मादिज्ञात् सर्वभूतः संवृतं राज्यम् अशोकस्तानुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वभूतः ऋजस्वामानिजज्वरे छन्दागुंसजज्वरे तस्मात् यदुस्तस्मादजायत तस्मादस्मा अजायन्त एकेशो भयादतः गावोहजज्वरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं प्रततुः अधिकाव्यकल्पयन् मुखं शिवस्य गौबाहो कागुरुपादामुच्छयते ब्राह्मणोः सुमुखमासीत् आहोराजन्यः कृतः पूर्वस्य द्वैश्चः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत
अघादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षम् शेष्णोऽग्नौ समवर्तत अभ्याम् भूगर्भस्तोत्राय तथा दुर्गागम् प्रकल्पयन् वेदाहमेवम् वृषम्भान्तम् आदित्यवर्णम् तमसस्वधारे सर्वाणि रूपाणि विचित्रीरा नामानि कृत्वा विवदनि यदास्थे यादावरस्ताद्मुदाजहार अग्रप्रविद्वान् प्रतिसत्सहस्रजा तमेवम् विद्वान् मृतमह्यवदे आन्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् देहागम् महिमानि स्मृजन्ते यत्र पूर्वे साध्यासन्ति देवाः ॐ नमो नारायणाय ॐ नभ्यः सम्बोधप्रदवेदाच्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधध्रुवमवेदे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमतः परस्तात् तमेवम् विद्वान् नन्ददयवदे अन्यपन्था विद्यते येनाय प्रजापतिश्चर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिदानन्ति योनिम् परेद्येनाम् पदमिच्छन्ति भेदतः यो देवेभ्यः नमते यो देवानाम् परोहितः पूर्वो यो देवेभ्यो जातः नमो निधाय ब्राह्मये रसम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे हरेस्तदे लक्ष्मीश्च पत्न्यौ अहोरात्र पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याक्तम् इष्टम् मनिषाणाम् अमुम् मनिषाणाम् सर्वम् मनिषाणाम् जातवेदसे सुनवामसोमभराति यतोनिदहादिवेदः सदः परिषदि दुर्गानि विश्वानामेव सन्धुन्दरिताध्यग्निः तामग्निवर्णाम् तपसाज्वलन्तीम् वैरोचनीम् कर्मफलेषु चक्षाम् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसुरहे नमः अग्ने त्वम् बालयानभ्यो अस्मान् स्वस्तिविदुर्गान् विश्वाः ऊष्मृद्वे बहुलानपूर्वे भवातो गायतनयाययो विश्वाणिनो दुर्गः जातवेदस्कन्धन्ननामादुरितादिपर्षि अग्ने त्रिवन्मनसागणामोऽस्माकम् बोद्धविता धनुनाम् सुखनाजितम् सहमानमग्रमग्निगुम्भवनात् सतस्तात् सरप्रदतु दुर्गानि विश्वासा मध्ये बोधिरिताध्यग्निः रत्नोशिवेत्योत्तरयतनोधानभ्यस्तस्य वाञ्छाग्नेर्धर्मम् विप्रय स्वासपथ्यम् भगवाय तस्वा दुष्टमहिजोनिषिक्तम् तमेन्द्रविष्णोर्णसञ्जनयम आकस्य विष्णुमपि सम्पसारो वैष्णवेम् लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् देवी दुषमाणा नाघात् विश्वाची भद्रात्मनस्य माना त्वया विश्वानुगमाना दुरुक्तान् बृहत्वदेव विदते सुमेराः त्वया दुष्टऋषर्भवति देवि त्वया ब्रह्मा तस्मैर्हृदत्वया त्वया दुष्टश्चित्रम् विन्दते वसुतानो सद्भद्रमिनो नमेदे वेदाम् महीन्द्रो ददातु वेदाम् देवे सरस्वती वेदाम् मे अश्विनामुपावादत्ताम् पुष्करत्रजा अप्सरासु जया वेदा गन्धर्वेषु जन्मनः दैवीम् वेदा सरस्वती वेदामाम् वेदा सुरभिर्कृताकृत् स्वाहा आमाम् वेदा सुरभिर्विश्वरूपा हिरण्यवर्णादिगतीशगम्याम् भोजस्वदेव यथा बिन्वमाना रमाम् वेदातु प्रदेशादुषन्ताम् मयि मेदाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु मयि मेदाम् मयि प्रजाम् मयीन्द्रियम् ददातु मयि मेदाम् मयि प्रजाम् मयि सूर्यो राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्
कर्मणा न प्रजया धनेन त्यागेनैकेऽमृतत्वमानशुः परेण नागं नीतं गुहायां विप्राजते तद्यतयो विशन्ते वेदान्तविज्ञानसुरच्यदार्था सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः हे ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अघरं विभापं परमेश्वबोधं यत्पुण्डरीकं पुरमध्यसग्रस्तं तत्राविदग्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेकस्य यः परः स महेश्वरः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यमहुदोधैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः यादेशुष्यपदमा शिवं बभूव धेनुः शिवाशरव्यायातमदयानो रुद्रमृणय यादे रुद्रशिवाधनूरघोरापापकाशिनी तयानस्तनुवासन्तमया गिरिशन्धाभिजागसी यामिषुं गिरिशन्तहस्ते विभर्षस्तवे शिवाङ्गिरधरां कर्माहिगं दे पुरुषं जगत् जगेण वचसाद्भागिरिसाक्षावदामसि यदा नत्सर्वमिज्जगत् यक्ष्मकं ध्रुवनासत् अध्यवोचतति भक्ता प्रथमो देव्योऽभिषक अयैकुश्चतुर्वान् जम्बयन् सर्वार्चयातु धान्यः अदौव्यस्ताम्रो अरुणोदमभृस्वमङ्गलः ये क्षेमागुं रुद्र अभितो दिक्षुसुदासहस्रतो महिषागुं मेढयीमहे अदौव्यो वसपतिनीलग्रीवो विलोहितः उदैनं गोपादृशिन्नदृशिन्नदहार्यः उदैनं विश्वाभूतानि दुष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये यस्य तत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चतन्मनस्वमूयोराग्नियोर्जयाम् यास्ते हस्तैषमपराधामगमो मम अवदत्यतनुस्वघुं सहस्राक्षुते शुते ऋषेर्जन्याणामुगाशिवोनस्वमना भव विध्यन्तमर्कवर्धिनो विशंस्यो बाणवागुम्मुत हरे छिन्नस्ते समापुरस्य निषङ्गति याते हेतिर्मेनुष्टमहस्ते बभूवधेतनुः तयास्मान् विश्वदस्तमयक्मया परिभुजा नमस्ते अस्त्वायुधायाय तदाय दृष्टमे उमाभ्यामुदधे नमो बाहुभ्यां तमधन्वने हरिवेदन्वनो हेतिरस्मान् प्रणक्तु विश्वतः अथो युजुस्तवारे मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्र नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वनाय च दूरे वनाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः स्थाराय नमः चम्बवे च मयोपवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः पार्थ्याय च भाष्याय च नमः प्रसरणाय जोत्तरणाय च नमः कार्याय लाभ्याय नमः शस्त्राय सैन्याय नमः शिलभ्याय प्रभाष्याय त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्धनान् मृत्योर्मुक्षीयमामृतात् पञ्चमे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे श्रेमश्च मे दृश्च मे विश्वं च मे महत्तमं च मे ज्ञात्रं च मे सूश्च मे मृदोश्च मे श्रेयं च मे लयश्च मरुदं च मे मृदं च मे यक्ष्मं च मे रामयश्च मे जीवादुश्च मे दीर्घायुध्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुधिरं च मे ॐ जोपां पुष्पं वेद
पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद आयतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नवामायतनम् आयतनवान् भवति यो विश्रतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसंयसायिने नमो वयं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् पावेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु विद्विषावहै ॐ शान्ति शान्ति शान्तिः अक्षरपदभ्रष्टं सर्वं गम्यतां देवनारायणि नमोस्तुते सर्वबन्धुमात्राणि सर्वादाक्षराणि च रिक्तानि क्षमस्वदायीश्वरः अपराधसहस्राणि क्रियन्ते हर्निशम्मयः रासोऽयमिति भामत्वा क्षमस्वदायीश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम अस्मात्कारुण्यभावेन रक्ष रक्षसायीश्वरः हरिः ओं दत्तश्रीसायीश्वरार्पणमस्तु हे गुरुभ्यो नमः हरिः
Gurudev, Jai Deva, Sai
स्वरूपिणी जननी नमः पार्वती पतये हर हर पार्वती पतये हर हर पार्वती पतये हर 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 शंकर पार्वती पतये
हर शंकर महादेवा रामं भजो रघुरामं भजो रामं भजो रघुरामं भजो रघुकुलतिलकं रामं भजो रामं भजो रघुरामं भजो दशरथतनयं रामं भजो दशमुखवर्धन रामं भजो वैदेही प्रिय रामं भजो हे वैकुण्ठवास रामं भजो हे वैकुण्ठवास रामं भजो रामं भजो रघुरामं भजो हे रघुकुलतिलकं रामं भजो रामं भजो रघुरामं भजो दशरथतनयं रामं भजो हे दशमुखवर्धन रामं भजो वैदेही प्रिय रामं भजो हे वैकुण्ठवास रामं भजो वैकुण्ठवास रामं भजो रघुरामं भजो कृष्ण कन्हैया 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 नंद कुमार कन्हैया नंद कुमार कन्हैया कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया रावण के बंसी अधरिया रावण के बंसी अधरिया राम मनोहर रास रचैया राम मनोहर रास रचैया राम मनोहर रास रचैया राम मनोहर रास रचैया हरि कन्हैया धरनागर श्याम कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया कन्हैया कृष्ण कन्हैया कन्हैया कृष्ण कन्हैया वरनंद कुमार कन्हैया वरनंद कुमार कन्हैया कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया कृष्ण कन्हैया बंसी अधरिया रावण के बंसी अधरिया राम मनोहर रास रचैया राम मनोहर रास रचैया धरनागर श्याम कन्हैया धरनागर श्याम कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया मधुसूदन साई कन्हैया कृष्ण कन्हैया जय माँ दया करो साई माँ
सीता राम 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 रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 श्री राम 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 रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 हे पतित पावन राम हे श्यामल कोमल राम हे पतित पावन राम हे श्यामल कोमल राम वही देहि प्रिय राम श्री राम राम जय राम वही देहि प्रिय राम श्री राम राम जय राम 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 श्री राम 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 बोलो राम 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 साई राम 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 साई राम राम रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 साई राम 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 साई राम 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 रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 पतित पावन राम हे श्यामल कोमल राम पतित पावन राम हे श्यामल कोमल राम हे वैदेही प्रिय राम श्री राम राम जय राम वैदेही प्रिय राम श्री राम राम जय राम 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 श्री राम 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 साई राम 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 साई राम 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 साई राम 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 रघुवर राम सीता राम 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 ये श्याम सुंदरा हे साई सुंदरा ये श्याम सुंदरा हे साई सुंदरा हे श्याम सुंदरा हे साई सुंदरा हे श्याम सुंदरा हे साई सुंदरा पुरीश्वरा हे साई सुंदरा हे श्याम सुंदरा हे साई सुंदरा हे श्याम सुंदरा
नंद गोपाला गोविंद हे आनंद नंद गोपाला गोविंद हे आनंद नंद गोपाला हे गोविंद हे आनंद नंद गोपाला मोहन मुरलीधरा श्याम गोपाला मंगल गिरिधारी हरे नटवर लाला मंगल गिरिधारी हरे नटवर लाला माधवा केशवा मदन गोपाला
महावीर राम तारे है जीवन सहारे राम तारे है जीवन सहारे आनंद के ये खोलते हैं द्वारे आनंद के ये खोलते हैं द्वारे नाम चाहो वो नाम बोलो नाम चाहो वो नाम बोलो मत बोलो भाव से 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 बोलो गोपाल बोलो गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल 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 गुरुमाधव मुरलीधारी नारायण गोपाल गुरुमाधव मुरलीधारी नारायण गोपाल नारायण गोपाल श्री हरि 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 नारायण गोपाल गिरधारी मुरारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल नारायण गोपाल श्री हरि नारायण गोपाल नारायण गोपाल श्री हरि नारायण गोपाल नारायण गोपाल श्री हरि नारायण गोपाल गिरधारी मुरारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल माधव मुरलीधारी नारायण गोपाल गुरुवायूरपुर श्री हरि कृष्ण नारायण गोपाल प्रेम से बोलो सब मिल बोलो सीताराम जय सीताराम प्रेम से बोलो सब मिल बोलो सीताराम जय सीताराम राधे श्याम जय राधे श्याम जय राधे श्याम जय राधे श्याम अल्लाहु अकबर
बोलो सीताराम धीर धीर शूर हनुमान की जय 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 पवन पुत्र आंजनेय हनुमान की जय पुत्र आंजनेय हनुमान की जय पवन पुत्र आंजनेय हनुमान की जय धीर शूर हनुमान की जय धीर धीर शूर हनुमान की जय सदा राम नाम जपत हनुमान की जय सदा राम नाम जपत हनुमान की जय राम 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 सदा राम नाम जपत हनुमान की जय सीता शोक नाश करण हनुमान की जय सीता शोक नाश करण हनुमान की जय धीर धीर शूर हनुमान की जय धीर धीर शूर हनुमान की जय पवन पुत्र आंजनेय हनुमान की जय पुत्र आंजनेय हनुमान की जय धीर शूर हनुमान की जय धीर धीर शूर हनुमान की जय सदा राम नाम जपत हनुमान की जय राम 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 सीता शोक नाश करण हनुमान की जय सीता शोक नाश करण हनुमान की जय धीर धीर शूर हनुमान की जय रामचंद्र रघुवीरा रामचंद्र रघुवीरा रामचंद्र रणधीरा रामचंद्र रघुवीरा रामचंद्र रणधीरा रामचंद्र रणधीरा ओ
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।